अब हाथ जोड़ के अपने कुल देवता, ग्राम देवता, अपने स्थान देवता सबका जो है मन में स्मरण करिए। ओम हरि ओम स्वस्ति न इंद्रो बृहस्पतिर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहस्पतिर्वा मरुतः पृथ्वीमातरः सुभञ्जावानो विदधे भुजगमयः अग्निर्यवामनवः सूर्यचक्षुषो विश्वेनो देवा अवसागमान्यः भद्रान् कर्णेभिः शृणुयाम देवां भद्रां वसेमाभ्यभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवं शस्तानोभिर्वशेमहि देवहितं जदायो शतमेन्दु शरदो अन्ति देवा जत्रानसुराजरसन्तनो नाम पुत्रास्तो यदपितरो भवन्ति मानो मर्यादिगतायुर्गन्तो आदितिर्द्यौरदितिरन्तरिक्षमलिते माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं मध्यो शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं